नमो नमः। अद्य रविवासरः रविवासरस्य विषयत्वेन संघवेः संघे उद्घोषितः अस्ति अत्रिणे पतितो वह्निः स्वयमेव उपशाम्यति। अत्रिणे पतितो वह्निः स्वयमेव उपशाम्यति अर्थात् यदा तृणं विहाय अन्यत्र कुत्रचित् अग्निः पतति अग्नौ दाहिका शक्तिः वर्तमानत्वेन स अग्निः दहनं कर्तुं न शक्नोति। अग्नेः निर्वापनं तत्रैव भवति। अत्रिणे पतितो वह्निः यदि तृणं भवेत् तर्हि अग्नेः विस्तारः तत्र भवितुं शक्नोति। तृणेन सह अग्निना प्रसारस्य संभावना वर्तते, निश्चित संभावना वर्तते। यत्र तृणं शुष्कं तृणम् अथवा तृणं भवति, शुष्कं भवतु वा न, तत्र अग्निः भवति चेत् अग्निः प्रसरति न सम्भाव्य भवति। अग्निः सम्पूर्णत्वेन प्रसरणशीलः भवति। आत्रिणे अग्निः न प्रसरति, तीणेषु अग्निः प्रसरति। वनं भवतु, ग्रामः भवतु, गृहं भवतु, अश्वशाला भवतu, गोशाला भवतu, विद्यालयः भवतu, यत्र तृणं यदि अग्निसंयोगः क्रियते अथवा केनापि क्रियते अथवा स्वतः केनापि संयुक्तः भूत्वा प्रवर्तते, अग्निः प्रसरति। अग्नेः प्रसरणगुणस्य परिव्याप्तिः शुष्के तृणे एव भवति, न तु अन्यत्र। आर्द्रे तृणे भवति अपि तत्र शनैः शनैः प्रसरणशीलः भवति अग्निः। अत्र अतृणे अर्थात् तृणं विहाय शुष्कं भवतु आर्द्रं भवतु वा, तृणं विहाय अन्यत्र अग्निः तथैव न प्रसरति यथा तृणे एव। अन्यत्र उपशाम्यति, अग्निः अन्यत्र न प्रसरति। अत्र अग्निः इति अर्थे यदि ज्ञानं गृह्यते लक्षणार्थे, सद्गुणाः गृह्यन्ते तर्हि तदपि युक्तं भवति। सर्वैः पठितं ज्ञातं भर्तृहरिणा लिखितं गुणज्ञेषु गुणा भवन्ति ते निर्गुणं प्राप्य भवन्ति दोषाः। गुणज्ञेषु गुणा भवन्ति ते निर्गुणं प्राप्य भवन्ति दोषाः। सुस्वादु तो यः प्रवहन्ति नद्यः, सुस्वादु तो यः प्रवहन्ति नद्यः, समुद्रमासाद्य
भवन्त्यपेयाः समुद्रमासाद्य भवन्त्यपेयाः। अर्थात गुणज्ञेषु गुणानां विस्तारः भवति, अगुणेषु गुणहीनेषु जनेषु गुणः न प्रसरणशीलाः भवन्ति, न परिव्याप्ताः भवन्ति। यदा गुणज्ञाः अन्येभ्यः गुणान् गृह्णन्ति तत्र गुणज्ञेषु गुणानां परिव्याप्तिः भवति, परन्तु मूर्खेषु गुणानां श्रवणेन अपि अमृतवचनानां श्रवणेन अपि अमृतवचनानां ग्रहणं न भवति, यत्र ग्रहणं न भवति तत्र विकासः न भवति। अत्र अग्नितित्वेन गुणाः यदि गृह्यन्ते तदपि युक्तं भवति अस्मिन् उदाहरणे। गुणाः एव गुणज्ञेषु स्वीक्रियन्ते, गुणज्ञः एव गुणान् स्वीकुर्वन्ति, मूर्खाः गुणान् न अभिजानन्ति, न जानन्ति। ये न जानन्ति ते कथं स्वीकारं करिष्यन्ति, ये स्वीकारं न करिष्यन्ति तदा प्रयोगं कथं करिष्यन्ति। ज्ञानं गुणाः एव ज्ञानेन विभान्ति, ज्ञानादनन्तरं प्रयोगे गुणाः पुनः देदीप्यन्ते। गुणज्ञेषु एव गुणाः विकासं यान्ति, न तु अगुणेषु। यथा अत्रिणे वह्निः न परिव्याप्तः भवति तथैव अगुणे गुणस्य विस्तारः भवितुं न अर्हति, उपशाम्यति। यथा अग्निः अत्रिणे उपशाम्यति तथैव गुणः एव अगुणे उपशाम्यति, न परिव्याप्तः भवति गुणः मूर्खेषु। यथा नद्यः अमृतत्वयायाः नद्यः जलं यदा समुद्रे पतन्ति तत्र नद्याः जलं लवणाक्तं भवति, मधुरत्वं नश्यति। नद्याः जलं स्वतः एव मधुरं, परन्तु समुद्रस्य जले लवणस्य प्रावल्यात् अयं गुणः न तत्र परिव्याप्तः भवति, निश्चिन्नः भवति। तत्रैव तथैव अगुणे यत्र गुणग्रहणस्य शक्ति नास्ति स कथं वा अमृतत्वस्य सद्गुणस्य ग्रहणं कृत्वा तस्य परिव्याप्तिं कर्तुम् अर्हिष्यति न। अतः यत् कथितमेव योग्ये एव ज्ञानस्य विस्तारः भवति, अयोग्ये ज्ञानस्य विस्तारः भवति इति सत्यं। यस्य नास्ति स्वयं प्रज्ञा शास्त्रं तस्य करोति किम्? शास्त्रं तस्य कृते एव प्रमाणकृतम् अस्ति, प्रमाणभूतम् अस्ति। यः प्रज्ञावान् भवति, यः अन्धः अस्ति तस्य कृते दर्पणः दर्पणेन किं प्रयोजनम्? अन्धस्य नेत्रहीनस्य अन्धस्य कृते दर्पणः किं करिष्यति? दर्पणस्य प्रयोजनं नास्ति तस्य कृते, यतोहि सः द्रष्टुं न शक्नोति, कथं शृङ्गारं करिष्यति? तदेव मूर्खाः गुणहीनत्वात् तेभ्यः ज्ञानप्रदानं वृथा एव भवति, समुद्रे वर्षणं वृथा तथैव भवति।
अतः बहु सम्यक् बहु समीचीनं समीचीनः विषयः अस्ति। अत्रिणे पतितो वह्निः श्वमेव उपशाम्यति, अतः ज्ञानं तेभ्यः प्रदातव्यम्। येषु ये ज्ञानस्य सद्व्यवहारं कर्तुं शक्यन्ते। नमो नमः।